नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे समेषां श्रोतॄणां स्वागतमस्ति। अद्य पञ्चाधिकशततमः पाठः वर्तते। विगते पाठे क्षमूष सहने इति वेट्कस्य धातोः रूपाणि सर्वेषु लकारेषु निगदितानि। ततः अग्रे अद्य कमुकान्तौ इति धातोः रूपाणि रूपसिद्धि प्रसंगे समागतानां सूत्राणां व्याख्यानपूर्वकम् उच्यन्ते। धातुरस्ति कमुकान्तौ, उदित अस्ति। कम धातुः मकारान्त। अस्मात् धातोः स्वार्थे अणिङ् प्रत्ययो भवति। सूत्रमस्ति कमेरणिङ्। पदद्वयमस्ति सूत्रे। कमेः इति एकम्, अणिङ् इति द्वितीयम्। कमेः इत्यत्र पञ्चम्येकवचनम्, अणिङ् इति प्रथमैकवचनम्। अर्थः स्पष्ट एव। कमेः धातोः अणिङ् स्यात्, अर्थविशेष निर्देशाभावात् स्वार्थे। यह प्रकृतेरर्थः स एव तस्याः विहितस्य प्रत्ययस्यापि अर्थः। प्रकृत्यर्थातिरिक्तः अर्थो नास्ति। यस्य प्रत्ययस्य स प्रत्ययः स्वार्थिकः भवति। कम धातोः स्वार्थे अणिङ् भवति। अणिङि णकारस्य इत् संज्ञा हलन्त्यम् इत्यनेन, अणकारस्य इत् संज्ञा चूटु इत्यनेन उभयोर्लोपो भवति। अवशिष्यते इकारः। कम इ अणिङ् प्रत्ययः अणित् वर्तते। अणित्वात् धातोः उपधायाः अकारस्य वृद्धिर्भवति। अतः उपधायाः अकारस्य वृद्धिर्भवति। ङीति णिति प्रत्यये परतः। अणित्वात् उपधायाः अकारस्य वृद्धौ आकारादेशे काम ई सम्मेलने कामी इति रूपं भवति। यद्यपि णिङ् प्रत्ययः ङित् अस्ति, ङित्वात् तस्मिन् परे वृद्धेः किङिति च इति निषेधेन भाव्यम् इति भवद्भिः आशंकितुं शक्यते। आशंक्यते यदि प्रत्ययः ङित् अस्ति णिङ्, तर्हि तस्मिन् परे वृद्धिः कथं भवति, वृद्धेः निषेधः कथं न भवति। गिति किति ङिति परतः गुणवृद्ध्योः निषेधः कथितः किङिति च इति सूत्रेण। स निषेधः अत्र प्रवर्तते। प्रवर्तते न वा न प्रवर्तते। तस्मात् न प्रवर्तते। ज्ञायते। तत्र निषेधस्य अप्रवृत्तौ कारणम् अवगम्यते। किं वदन्तु। नहीं न जानन्ति। ज्ञातव्यं न। किङिति च इति सूत्रस्य अर्थः कः। का वृत्तिः लिखिता वर्तते सूत्रस्य। किङिति च इति सूत्रस्य वृत्तिः का अस्ति। गित् कित् ङिन् निमित्ते इगलक्षणे गुणवृद्धि न स्तः। गिति किति ङिति च परे तन्निमित्तके गुणवृद्धि निषिध्येते।
हाँ? कीदृशः गुणः निषिध्यते, कीदृशी वृद्धिः निषिध्यते। यह गुणः या च वृद्धिः इगलक्षणः अस्ति, इगलक्षणा वा अस्ति। इगलक्षणस्य गुणस्य इगलक्षणायाः वृद्धेः निषेधो भवति। वृत्तौ एव लिखितं वर्तते इगलक्षणे गुणवृद्धिः न स्तः। इगलक्षणे इत्यनेन कः अर्थः ज्ञायते? कः गुणः इगलक्षणः, का वृद्धिः इगलक्षणः? वदन्तु। कं गुणम् इगलक्षणं मन्यन्ते भवन्तः, कां वृद्धिम् इगलक्षणां मन्यन्ते? यत्र इको गुणवृद्धि इति परिभाषा प्रवर्तते, तया परिभाषया यत्र षष्ठ्यन्तम् इकः इति स्थानिबोधकं पदम् उपतिष्ठते स गुणः इगलक्षणः, सा वृद्धिः इगलक्षणः। इको गुणवृद्धि इति परिभाषा अस्ति। परिभाषा कुत्र प्रवर्तते? यत्र अनियमो भवति। गुणविधौ वृद्धिविधौ यत्र अनियमः, किं विषयकः अनियमः? स्थानी विषयकः अनियमः। यत्र स्थानी न निर्दिष्टः तत्र अनियमः। कस्य स्थाने गुणः स्यात्, कस्य स्थाने वृद्धिः स्यात्, तदा अनियम प्रसंगे नियमार्थं परिभाषा उपस्थिता भवति। यत्र गुणवृद्धि विधौ स्थानी अनिर्दिष्टः तत्र स्थानिनो निर्देशाय इको गुणवृद्धि इति परिभाषा प्रवर्तते। परिभाषया इकः इति स्थानिबोधकं षष्ठ्यन्तं पदम् उपस्थितं भवति, तदा सः गुणः इकः स्थाने भवति, सा वृद्धिः इकः स्थाने भवति। स्पष्टमस्ति? यथा मृजेर्वृद्धि, मृजेः धातोः वृद्धिर्भवति, स्थानी उक्तः कस्य भवति वृद्धिः? जकारस्य वा, ऋकारस्य वा, मकारस्य वा, सम्पूर्णस्य धातोः स्थाने वा, कस्य स्थाने वृद्धिर्भवति? तत्र स्थानिनः अनिर्देशात् इको गुणवृद्धि इति परिभाषया इकः इति षष्ठ्यन्तं पदम् उपस्थितं भवति। मृजेः इको वृद्धिर्भवति। मिदेर्गुणः इत्यत्र परिभाषया इकः इति पदम् उपतिष्ठते। मिदेः इको गुणो भवति। सार्वधातुकार्धातुकयोः इत्यत्र परिभाषया इकः इति पदम् उपस्थाप्यते। सार्वधातुकार्धातुकयोः प्रत्यययोः परयोः इगन्ताङ्गस्य गुणो भवति। परिभाषया उपस्थितम् इकः इति पदम् अङ्गस्य इति विशेष्यम् इकः इत्यत्र तदन्त विधौ इगन्तस्य अङ्गस्य इत्येवं क्रमेण अर्थो भवति। तादृशे इगलक्षणे ये गुणवृद्धि ते निषिध्यते। अत्र वृद्धिः केन सूत्रेण भवति? अत उपधायाः। तत्र स्थानिनः अनियमः अस्ति, अनियमो नास्ति। अत्र तु स्थानी निर्दिष्ट एव वर्तते। अतः उपधायाः, उपधाभूतस्य अकारस्य स्थाने वृद्धिर्भवति इति नीति प्रत्यये परतः। अत्र तु स्थानी निर्दिष्ट एव अस्ति सूत्रे, अतः इको गुणवृद्धि इति परिभाषा अत्र न प्रवर्तते। अतः इयं वृद्धिः इगलक्षणा वृद्धिः नास्ति। अतः नीति प्रत्यये परतः अपि किङिति च इति निषेधो न भवति। ध्यातव्यम् एतत् सर्वम्। वृद्धौक्ततायां कामी इति रूपं जातं, तस्य
सनाद्यन्ता धातवः इति धातुसंज्ञा भवति। तदानीम् अणिङन्तो धातुः जातः कामी इति। स्वयं धातुः ङित् वर्तते, णिङ प्रत्ययः ङित् अस्ति, प्रत्ययस्य ङित्वात् णिङन्तो धातुः कामी इति ङित् भवति। ङित्वात् अनुदात्त ङित् आत्मनेपदम् इति आत्मनेपदं भवति। उपदेशे यत् अनुदात्तत्वं तेन णिङः अभावे अपि अनुदात्तत्वात् आत्मनेपदं भवति। णिङन्तात् अपि आत्मनेपदं, णिङ रहितात् अपि आत्मनेपदम्। कामी इति धातोः लटि लकारे लटः स्थाने प्रथम पुरुष एकवचने तादेशे कर्तरि शप इति शपि अनुबंध लोपे कामी अ त इत्यत्र शपः सार्वधातुकत्वात् तस्मिन् परे कामी इति धातु इकारस्य सार्वधातुकार धातुकयोः इति गुणे इगन्तम् अंगम् अस्ति कामी इति, तस्य अन्त्यस्य इकः इकारस्य स्थाने गुणः भवति एकारः कामे अ त एकारस्य अयादेशे कामयत त प्रत्यये टेः इत आत्मनेपदानां तेरे इति एत्वे रूपं जातं कामयते। कामयते कामयेते कामयन्ते कामयसे कामयेथे कामयद्वे कामये कामयावहे कामयामहे। अयं धातुः बाहुल्येन प्रयुज्यते। यथा क्षम धातोः तथैव कम धातोः अपि प्रयोग प्राचुर्यं दृश्यते लोके अपि शास्त्रेष्वपि। न त्वहं कामये राज्यं न स्वर्गं न पुनर्भवं कामये दुःखतप्तानां प्राणिनामार्तिनाशनम्। स्मर्यते पद्यं न स्मर्यते महामनसां मालवीय महाभागानां काशी हिंदू विश्वविद्यालय संस्थापकानां सनातन धर्म रक्षाव्रतीनां सनातन पुरुषाणाम् अयं प्रियः श्लोकः आसीत्। ध्येयवाक्यम् इदम् आसीत् तेषां। कः अर्थः अस्ति श्लोकस्य? न त्वहं कामये राज्यं, राज्यं मया नेप्सितं, न स्वर्गं, स्वर्गम् अपि अहम् आत्मार्थं न वाञ्छामि, न इच्छा विषयः अस्ति। स्वर्गः अपि इच्छा विषयो नास्ति। न पुनर्भवं, न अपुनर्भवं कामये। पुनर्भवः पुनरपि जननं पुनरपि मरणं, पुनर्भवः नास्ति यत्र स अपुनर्भवः मोक्षः। अपुनर्भव शब्दस्य अर्थः अस्ति मोक्षः। अपुनर्भवम् अपि अहं न कामये, मोक्षम् अपि न वाञ्छामि। तर्हि किं वाञ्छसि? किं काम्यते त्वया? उच्यते कामये दुःखतप्तानां प्राणिनाम् आर्तिनाशनम्। अस्यां भुवि अस्मिन् संसारे ये जनाः, ये लोकाः, ये जीवाः, ये प्राणिनः दुःखिनः सन्ति, तेषां दुःखम् अहम् अपहरेयम्, पुनः पुनः जीवनं गृहीत्वा। एकस्मिन्नेव जीवने नहीं, मृतः सन् अहं पुनरपि अस्मिन् लोके जन्म गृह्णीयाम्। अजन्म गृहीत्वा किं कुर्याम्? दुःखिनां प्राणिनां दुःखं हरेयम्, कष्टं हरेयम् इत्येव मया काम्यते। कामये भारद्वयं प्रयोगः
वर्तते उत्तम पुरुषैक वचने कामी धातोः प्रयोगः वर्तते। लटि रूपाणि युक्तानि इदानीं लिटि कामी इति णिङन्तो धातुः तस्मात् धातोः परोक्ष लिट् इति परोक्षानुद्यतन भूतकाले अर्थे लिट् लकारः लिटि परे कामी धातोः आम प्रत्ययो भवति। सूत्रमस्ति कास् प्रत्ययादाम मंत्रे लिटि तत्र वार्तिकम् अस्ति कास्यने काच आम वक्तव्यः। अयं कामी इति धातुः अनेकाच अपि वर्तते प्रत्ययान्तोऽपि वर्तते तो प्रत्ययान्तत्वाद् वा अनेकाश्त्वाद् वा अस्मात् धातोः भवति आम प्रत्ययः। कामी आम आमः इति सूत्रेण आमः परस्य लिटः लुक् भवति। लिटो लुकि कामी आम इति रूपम्। आम इति आर्धधातुकं वर्तते। आर्धधातुक संज्ञा अस्ति। आर्धधातुकत्वात् तस्मिन् परे कामी इत्यत्र यः इकारः तस्य इकारस्य गुणः प्राप्तो भवति सार्वधातुकार्धधातुकयोः इति सूत्रेण। तं गुणं बाधित्वा अग्रे सूत्रं वक्ष्यमाणम् अस्ति। इदानीं पर्यन्तं तु नागतम् अस्ति। अत्रैव लुङि लकारे रूपसिद्धि प्रसंगे सूत्रम् आयाति णेरणिति। अनेन सूत्रेण अनिदादौ आर्धधातुके परे णेर् लोपो भवति। अनिदादिः आर्धधातुक संज्ञकः प्रत्ययः अस्ति आम्। तस्मिन् परे कामी इत्यत्र यः णिः इकारः तस्य लोपः प्राप्तो भवति। इकारस्य लोपः प्राप्तः। तं लोपं बाधित्वा इकारस्य स्थाने अयादेशो विधीयते। सूत्रमस्ति अयामन्ताल्वाये त्विष्णुषु। सूत्रेऽस्मिन् पदद्वयम् द्वे पदे वर्तेते के अय प्रथमैकवचनान्तम्। अग्रे समस्तम् एकं पदम् आमन्ताल्वाये त्विष्णुषु इति सप्तमी बहुवचनान्तम् एकं पदम्। आम च अन्तश्च आलुश्च आय्यश्च इत्नुश्च इष्णुश्च इति आमन्ताल्वाये त्विष्णवः तेषु आमन्ताल्वाये त्विष्णुषु। सर्वे प्रत्ययाः सन्ति। आम प्रत्ययः अस्ति अत्रैव कामी धातोः लिटि परे आम आम प्रत्ययो विहितः। एवमेव अन्त इति प्रत्ययः अस्ति। उणादिषु झच् प्रत्ययो भवति। चकारस्य संज्ञायां झ इति अवशिष्यते। झकारस्य झोन्तः इति अन्तादेशे कृते अन्त इति प्रत्ययो भवति। तस्मिन् अन्त प्रत्यये परे आमी प्रत्यये परे अन्त प्रत्यये परे आम अन्त आलु। आलुः अपि प्रत्ययः अस्ति। कृत्सु आलुः प्रत्ययः अस्ति। तस्मिन् आलौ प्रत्यये परे आय्यः उणादिषु प्रत्ययः अस्ति।
तस्मिन् आय्य प्रत्यये परे इत्नुः अयमपि उणादिषु प्रत्ययः अस्ति इत्नौ प्रत्यये परे इष्णुः इष्णुः अपि प्रत्ययः अस्ति एतेषु प्रत्ययेषु परतः किं भवति अय इति आदेशो भवति कस्य भवति अय आदेशः अय आदेशः कस्य भवति णेः णेः इकारस्य णेः इकारस्य अयादेशो भवति इकारस्य स्थाने अय इति आदेशो भवति णेरण्टि इति सूत्रात् णेः इति आगतम् णेरण्टि इति सूत्रं पूर्वम् अस्ति 150तमम् अयामन्ताल्वायि इत्यादि सूत्रं 55तमं वर्तते षष्ठस्य चतुर्थे पादे णेः इति अनुवृत्तम् णेः इति षष्ठ्यन्तम् अतः अर्थः जायते णेः स्थाने अय आदेशो भवति आमादिषु प्रत्ययेषु परतः इति अस्य सूत्रस्य अर्थः जातः आम अन्त आलु आय्य इत्नु इष्णु एषु प्रत्ययेषु णेरयादेशः स्यात् तत्र प्रश्नो भवति किमर्थम् इदं सूत्रं कामी अग्रे आम वर्तते आमी प्रत्यये परे कामी इति इकारस्य सार्वधातुक अर्धातुकयोः इत्यनेन गुणो भविष्यति एकारः एकारस्य अयादेशो भविष्यति अयादेशे कृते कामयाम इति रूपं जातम् इकारस्य अयादेशे कृते अपि कामयाम इत्येव रूपं सेत्स्यति अयादेशाभावे अपि इकारस्य गुणे कृते एकारस्य स्थाने अयादेशे कृते कामयाम इति रूपं सिद्ध्यत्येव तर्हि किमर्थम् इदं सूत्रम् इति प्रश्नः अस्ति तस्य प्रश्नस्य उत्तरं दीयते वक्ष्यमाण लोपापवादः लोप विधायकं सूत्रं वक्ष्यते अग्रे णेरनिति इति तेन किं भवति अनिदादौ अर्धधातुके परे णेर् लोपो भवति अत्र अनिदादिः अर्धधातुक प्रत्ययः अस्ति आम् तस्मिन् परे कामी इति णेः इकारस्य लोपः प्राप्तः गुणं बाधित्वा लोपः प्राप्तः लोपे कृते तो कामां भविष्यति इष्टमस्ति कामयाम् अतः तं लोपं बाधित्वा अनेन सूत्रेण अयादेशो विधीयते अयं लोपापवादः वक्ष्यमाण लोपापवादः वक्ष्यमाणस्य लोपस्य णेरनिति इत्यस्य अयम् अपवादो वर्तते लोपं बाधित्वा णेः स्थाने अयादेशो भवति णेः इकारस्य स्थाने अयादेशे कृते कामय आम इति रूपं जातं सम्मेलने कामयाम इति रूपं जातम् लिटः आमः इत्यनेन लुक् कृतः एव कामयाम इति आमन्तात् क्रेञ्च अनुप्रयुज्यते लिटि इत्यनेन क्रियलिट् भोस्लिट् अश्लिट् इत्येतेषां त्रयाणाम् अनुप्रयोगो भवति क्रमशः क्रियलिट् इत्यनुप्रयोगे कामयां क्रियलिट् लिटः स्थाने परस्मैपदं वा भवतु आत्मनेपदं वा यतोहि क्रियधातुः उभयपदी वर्तते इत्वात् स्वरितइतः कर्तृभिप्राये क्रियाफले कर्तृगामिनी क्रियाफले स्वरितेतः इतश्च धातोः आत्मनेपदं भवति परगामिनी क्रियाफले परस्मैपदम् अपि भवति किम् अत्र परस्मैपदं भवतु अथवा
आत्मनेपदं भवतु अथवा उभयम् अपि भवतु, किं भवतु तत्र नियामकं किमपि अस्ति, सूत्रं किमस्ति, सूत्रं वदन्तु, पठितम् एव सर्वं, केन सूत्रेण किं भवति, आम प्रत्ययवत् क्रियोनुप्रयोगस्य, आम प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात्। यदि आम प्रत्यय से या प्रकृति स्वप्रकृति भूतो धातु यदि आत्मनेपदी अस्ति तर्हि अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदम् एव भवति, न परस्मैपदम्। अत्र आम प्रत्यय प्रकृति भूतः धातुः अस्ति, कम धातुः, सः अनुदात्तेत्वात् आत्मनेपदी अस्ति, अतः अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदम् एव भवति। अतः आत्मनेपदे रूपाणि भवन्ति, कामयाञ्चक्रे, कामयाञ्चक्राते, कामयाञ्चक्रिरे, कामयाञ्चक्रिषे, कामयाञ्चक्राते, कामयाञ्चक्रिड्वे, कामयाञ्चक्रे, कामयाञ्चक्रिवहे, कामयाञ्चक्रिमहे। भूधातुस्तु परस्मैपदी एव वर्तते, असधातुः अपि परस्मैपदी एव वर्तते, अतः भूलित् इत्यनुप्रयोगे कामयां बभूव, कामयां बभूवतुः, कामयां बभूवुः, कामयां बभूविथ, कामयां बभूवतुः, कामयां बभूव, कामयां बभूव, कामयां बभूविव, कामयां बभूविम इति रूपाणि। अश्लित् इत्यनुप्रयोगे कामयामास, कामयामासतुः, कामयामासुः, कामयामासिथ, कामयामासतुः, कामयामास, कामयामास, कामयामासिव, कामयामासिम इति रूपाणि। आयादय अर्धातुके वा अर्धातुक विवक्षायां विकल्पेन भवति। आयादिषु अयम् णिङ् अपि आगच्छति, आयः, इयङ्, णिङ् एते त्रयः आयादयः सन्ति। अयमपि यथा आयः भवति आर्धातुक लकारेषु विकल्पेन, तथैव अयमपि विकल्पेन भवति। तो लिट् लकारः आर्धातुकः, तत्र आय प्रत्यय पक्षे अणिङ् प्रत्यय पक्षे रूपाणि उक्तानि, अणिङ् प्रत्ययाभावे कम धातोः रूपाणि, कम धातोः लिटि धातोर्द्वित्वे अभ्यास कार्ये, अभ्यासे ककारस्य चुत्वे चकारे, चकारस्य चर्त्वे चकारे, च कम अग्रे प्रत्यय योगे चकमे, चकमाते, चकमिरे, चकमिषे, चकमाथे, चकमिद्वे, चकमे, चकमिवहे, चकमिमहे इति लिटि रूपाणि उक्तानि। अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।